त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा अर्थं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवाधातारम् अवानुचानमौ शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तो तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादीं पूर्वमुच्चार्य वरुणादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुतुलसितं तारेण रुद्धम् एतत्तमनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नाथसन्धानं संहिता सन्धिः स्वैषा गणेशविद्यात् गणकर्षिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमं कुशधारणं तदञ्च वरदं हस्तैर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानकम्पिनं देवं जगत्कारणमर्चितम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरस्वाहा नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने सुसुताय श्रीवरदमूर्तये नमो नमः स्वाहा लक्ष्मीगणेश भगवान् की जय।